ओम श्री परमात्मने नमः श्रीमद् भगवत् गीता अधः पंचदशो अध्यायः पुरुषोत्तम प्राप्ति योगः श्री भगवान् उवाच ऊर्ध्वमूलम् अधश्चाकम् अस्पर्धम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रस्तुतास्तस्य शाखा గుణ ప్రవృద్ధా విషయ ప్రవాళా అత్యమూల్యాననుసంతని కమానుబంధీని మనుష్యలోకే నూపమస్హతలభ్యే నాంతో నీర్నచేం సువిరుడమూలం అసంగశస్ దృఢేణి ततः तत्परिमार्गतव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाध्यं पुरुषं प्रपद्ये गतप्रवृत्ति प्रसृता पुराणे निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुः संज्ञैः गच्छन्तमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शंसा को न पावकः यद्गत्वा न निवर्तन्ते मम ममैवांसो जीवलोके जीवबोधक् सनातनः मनक्षष्टानेन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यश्चापृत्कामतीस्वरः गृही संयाति वायुर्गन्धनिवासयात् स्तोत्रं चिक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जां वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषाः यतन्तो योगिनश्चैनं पश्यन्त्यत्मन्यवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्त्यचेतसः यदा दित्यगतं तेजो जगद्भासयते खिलं यश्चन्द्रमसि यश्चाग्नौ तत्तेजो विद्धि मामकं गामा विश्य भूतानि धारयाम्यह मोजसा पौर्णमी चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदिसन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर् अव्यय ईश्वरः यस्मात् अक्षरमतेतोहं अक्षरादपि तो चोत्तमः अतोस्मि लोके वेदे च प्रतित पुरुषोत्तमः यो मामेव मसंमूढो जानाति पुरुषोत्तमं स सर्वविद् भजति सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघा एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासुपनिषत् ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे పురుషోత్తమ ప్రాప్తిగో నా పంచదశోధ్యాయ సర్వం శ్రీకృష్ణార్పణమస్తు